जय जय श्री सुदर्शन ఇది గరుడ పంచాశత్ పార్ట్ 2 స్టెప్ 3 శ్రీమాన్ వెంకటనాథార్య కవితార్కికకేసరీ వేదాంతాచార్యవర్యో మే సన్నిధత్తాం సదా హృది సాంద్రక్రోధానుబంధాత్ సరసినఖముఖే పాదపే గండశైలే तुण्डाग्रे कण्ठरन्ध्रे तदनु च जठरे निर्विशेषं युयुत्सु सान्द्रक्रोधानुबन्धात् सरसिनखमुखे पादपे गण्डशैले तुण्डाग्रे कण्ठरन्ध्रे तदनु च जठरे निर्विशेषं युयुत्सु सान्द्रक्रोधानुबन्धात् सरसिनखमुखे पादपे गण्डशैले तुण्डाग्रे कण्ठरन्ध्रे तदनु च जठरे निर्विशेषं युयुत्सु अव्यादस्मानभव्यादविदितनखरश्रे निदंश्राभिघातौ जीवग्राहं गृहीत्वा कमठकरटिनौ भक्षयन् पक्षिमल्लः अव्यादस्मानभव्यादविदितनखरश्रे निदंश्राभिघातौ जीवग्राहं गृहीत्वा कमठकरटिनौ भक्षयन् पक्षिमल्लः अव्यादस्मानभव्यादविदितनखरश्रे निदंश्राभिघातौ जीवग्राहं गृहीत्वा कमठकरटिनौ भक्षयन् पक्षिमल्लः अल्पः कल्पान्तलीला नटमकुटसुधासूतिखण्डो बहूनाम् निस्सारस्त्वद्भुजाद्रेरनुभवतु मुधा मन्थनं त्वेष सिन्धुः अल्पः कल्पान्तलीला नटमकुटसुधासूतिखण्डो बहूनाम् निस्सारस्त्वद्भुजाद्रेरनुभवतु मुधा मन्थनं त्वेष सिन्धुः अल्पः कल्पान्तलीला नटमकुटसुधासूतिखण्डो बहूनाम् निस्सारस्त्वद्भुजाद्रेरनुभवतु मुधा मन्थनं त्वेष सिन्धुः राकाचन्द्रस्तु राहो स्वमिति कथयतः प्रेक्ष्य कद्रूकुमारान् सान्तरहासं खगेन्द्रः सपदिहृतसुधस्त्रायतामायतान्नः राकाचन्द्रस्तु राहो स्वमिति कथयतः प्रेक्ष्य कद्रूकुमारान् सान्तरहासं खगेन्द्रः सपदिहृतसुधस्त्रायतामायतान्नः राकाचन्द्रस्तु राहो स्वमिति कथयतः प्रेक्ष्य कद्रूकुमारान् सान्तरहासं खगेन्द्रः सपदिहृतसुधस्त्रायतामायतान्नः आरादभ्युत्थितैरावतममितजवोदञ्चदुच्चैः जातक्षोभम् विमथ्नन् दिशि दिशि दिविषद्वाहिनीशम् क्षणेन आरादभ्युत्थितैरावतममितजवोदञ्चदुच्चैः जातक्षोभम् विमथ्नन् दिशि दिशि दिविषद्वाहिनीशम् क्षणेन आरादभ्युत्थितैरावतममितजवोदञ्चदुच्चैः जातक्षोभम् विमथ्नन् दिशि दिशि दिविषद्वाहिनीशम् क्षणेन भ्राम्यन् सव्यापसव्यम् सुमहति मिषति स्वर्गिसार्थे सुधार्थम् प्रेङ्खन्नेत्रश्रियम् नः प्रकटयतु चिरम् पक्षवान् मन्थशैलः भ्राम्यन् सव्यापसव्यम् सुमहति मिषति स्वर्गिसार्थे सुधार्थम् प्रेङ्खन्नेत्रश्रियम् नः प्रकटयतु चिरम् पक्षवान् मन्थशैलः भ्राम्यन् सव्यापसव्यम् सुमहति मिषति स्वर्गिसार्थे सुधार्थम् प्रेङ्खन्नेत्रश्रियम् नः प्रकटयतु चिरम् पक्षवान् मन्थशैलः
अस्थानेषु ग्रहाणाम् अनियत विहितानन्तवक्रातिचाराः विश्वोपाधिव्यवस्था विगमविलुलित प्रागवागादिभेदाः अस्थानेषु ग्रहाणाम् अनियत विहितानन्तवक्रातिचाराः विश्वोपाधिव्यवस्था विगमविलुलित प्रागवागादिभेदाः अस्थानेषु ग्रहाणाम् अनियत विहितानन्तवक्रातिचाराः विश्वोपाधिव्यवस्था विगमविलुलित प्रागवागादिभेदाः द्वित्राः सूत्रामभक्तग्रहकलह विधावण्डचेन्द्रस्य चण्डाः पक्षोत्क्षेपा विपक्षक्षपनसरभसा शर्म मे निर्मिमीरन् द्वित्राः सूत्रामभक्तग्रहकलह विधावण्डचेन्द्रस्य चण्डाः पक्षोत्क्षेपा विपक्षक्षपनसरभसा शर्म मे निर्मिमीरन् द्वित्राः सूत्रामभक्तग्रहकलह विधावण्डचेन्द्रस्य चण्डाः पक्षोत्क्षेपा विपक्षक्षपनसरभसा शर्म मे निर्मिमीरन् तत्तत्प्रत्यर्थिसारावधिविहितमृषारोषगन्धोरुषान्धैः एकः क्रीडन्ननेकैः सुरपतिसुभटैरक्षतो रक्षतान्नः तत्तत्प्रत्यर्थिसारावधिविहितमृषारोषगन्धोरुषान्धैः एकः क्रीडन्ननेकैः सुरपतिसुभटैरक्षतो रक्षतान्नः तत्तत्प्रत्यर्थिसारावधिविहितमृषारोषगन्धोरुषान्धैः एकः क्रीडन्ननेकैः सुरपतिसुभटैरक्षतो रक्षतान्नः अन्योन्याबद्धलक्षापहरणविहितामन्दमात्सर्यतुङ्गैः अङ्गैरेव स्वकीयैरहमहमिकया मानितो वैनतेयः अन्योन्याबद्धलक्षापहरणविहितामन्दमात्सर्यतुङ्गैः अङ्गैरेव स्वकीयैरहमहमिकया मानितो वैनतेयः अन्योन्याबद्धलक्षापहरणविहितामन्दमात्सर्यतुङ्गैः अङ्गैरेव स्वकीयैरहमहमिकया मानितो वैनतेयः अस्तव्योमान्तमन्तर्हितनिखिलहरिन्मण्डलम् चण्डभानोः लुण्टाकैर्यैरकाण्डे जगदखिलमिदम् शर्वरीवर्वरीति अस्तव्योमान्तमन्तर्हितनिखिलहरिन्मण्डलम् चण्डभानोः लुण्टाकैर्यैरकाण्डे जगदखिलमिदम् शर्वरीवर्वरीति अस्तव्योमान्तमन्तर्हितनिखिलहरिन्मण्डलम् चण्डभानोः लुण्टाकैर्यैरकाण्डे जगदखिलमिदम् शर्वरीवर्वरीति प्रेङ्कोलत्स्वर्गगोलस्खलदुडुनिकरस्कन्धबन्धान् रम्भोभिस्तैर्मदम्हो हरतु तरलितब्रह्म सद्मा गरुत्मान् प्रेङ्कोलत्स्वर्गगोलस्खलदुडुनिकरस्कन्धबन्धान् रम्भोभिस्तैर्मदम्हो हरतु तरलितब्रह्म सद्मा गरुत्मान् प्रेङ्कोलत्स्वर्गगोलस्खलदुडुनिकरस्कन्धबन्धान् रम्भोभिस्तैर्मदम्हो हरतु तरलितब्रह्म सद्मा गरुत्मान् यस्वाङ्गे सङ्गरान्तर्गरुदनिललवस्तम्भिते जम्भशत्रौ कुण्ठास्त्रे सन्नकण्ठम् प्रणयति पवये पक्षलेशम् दिदेश यस्वाङ्गे सङ्गरान्तर्गरुदनिललवस्तम्भिते जम्भशत्रौ कुण्ठास्त्रे सन्नकण्ठम् प्रणयति पवये पक्षलेशम् दिदेश यस्वाङ्गे सङ्गरान्तर्गरुदनिललवस्तम्भिते जम्भशत्रौ कुण्ठास्त्रे सन्नकण्ठम् प्रणयति पवये पक्षलेशम् दिदेश सोऽस्माकम् संविधत्ताम् सुरपतिपृतना द्वन्द्वयुद्धैकमल्लः
माङ्गल्यम् वालखिल्यद्विजवरतपसाम् कोऽपि मूर्तो विवर्तः सोऽस्माकम् संविधत्ताम् सुरपतिपृतना द्वन्द्वयुद्धैकमल्लः माङ्गल्यम् वालखिल्यद्विजवरतपसाम् कोऽपि मूर्तो विवर्तः सोऽस्माकम् संविधत्ताम् सुरपतिपृतना द्वन्द्वयुद्धैकमल्लः माङ्गल्यम् वालखिल्यद्विजवरतपसाम् कोऽपि मूर्तो विवर्तः रुद्रान् विद्राव्यसेन्द्रान् हुतवः सहितम् गन्धवाहम् गृहीत्वा कालम् निष्काल्य धूत्वा निर्वृतिधनपती पाशिनम् क्लेशयित्वा रुद्रान् विद्राव्यसेन्द्रान् हुतवः सहितम् गन्धवाहम् गृहीत्वा कालम् निष्काल्य धूत्वा निर्वृतिधनपती पाशिनम् क्लेशयित्वा रुद्रान् विद्राव्यसेन्द्रान् हुतवः सहितम् गन्धवाहम् गृहीत्वा कालम् निष्काल्य धूत्वा निर्वृतिधनपती पाशिनम् क्लेशयित्वा सर्पाणाम् छाद्मिकानाम् अमृतमयपनप्रापणप्राप्तदर्पः निर्बाधम् क्वापि सर्पन् अपहरतु हरेरौपवाह्यो मदंहः सर्पाणाम् छाद्मिकानाम् अमृतमयपनप्रापणप्राप्तदर्पः निर्बाधम् क्वापि सर्पन् अपहरतु हरेरौपवाह्यो मदंहः सर्पाणाम् छाद्मिकानाम् अमृतमयपनप्रापणप्राप्तदर्पः निर्बाधम् क्वापि सर्पन् अपहरतु हरेरौपवाह्यो मदंहः भुग्नभ्रूर्भ्रूकुटीभृद्भ्रमदमितगरुक्षोभितस्मान्तरिक्षः चक्राक्षो वक्रतुण्डः खरतरखरक्रूरदंष्ट्राकरालः भुग्नभ्रूर्भ्रूकुटीभृद्भ्रमदमितगरुक्षोभितस्मान्तरिक्षः चक्राक्षो वक्रतुण्डः खरतरखरक्रूरदंष्ट्राकरालः भुग्नभ्रूर्भ्रूकुटीभृद्भ्रमदमितगरुक्षोभितस्मान्तरिक्षः चक्राक्षो वक्रतुण्डः खरतरखरक्रूरदंष्ट्राकरालः पायादस्मानपायाद्भयभरविगलद्दन्दशूकेन्द्रशूकः शौरेः सङ्क्रन्दनादिप्रतिभटपृतना क्रन्दनस्यन्दनेन्द्रः पायादस्मानपायाद्भयभरविगलद्दन्दशूकेन्द्रशूकः शौरेः सङ्क्रन्दनादिप्रतिभटपृतना क्रन्दनस्यन्दनेन्द्रः पायादस्मानपायाद्भयभरविगलद्दन्दशूकेन्द्रशूकः शौरेः सङ्क्रन्दनादिप्रतिभटपृतना क्रन्दनस्यन्दनेन्द्रः अर्यम्नाधुर्ययोऽत्रग्रसनभयभृता सान्त्वितोऽनूरुबन्धात् कोदण्डज्याम् जिघृक्षेतिति चकितधिया शङ्कितः शङ्करेण अर्यम्नाधुर्ययोऽत्रग्रसनभयभृता सान्त्वितोऽनूरुबन्धात् कोदण्डज्याम् जिघृक्षेतिति चकितधिया शङ्कितः शङ्करेण अर्यम्नाधुर्ययोऽत्रग्रसनभयभृता सान्त्वितोऽनूरुबन्धात् कोदण्डज्याम् जिघृक्षेतिति चकितधिया शङ्कितः शङ्करेण कल्पे कल्पेतमाते मतिरिति हरिणाप्यादरेणानुनीतः पक्षीन्द्रस्त्रायताम् नः फणधरमहिषी पत्रभङ्गापहारी कल्पे कल्पेतमाते मतिरिति हरिणाप्यादरेणानुनीतः पक्षीन्द्रस्त्रायताम् नः फणधरमहिषी पत्रभङ्गापहारी कल्पे कल्पेतमाते मतिरिति हरिणाप्यादरेणानुनीतः पक्षीन्द्रस्त्रायताम् नः फणधरमहिषी पत्रभङ्गापहारी छायाताक्ष्याणहीनाम् फणमणिमुकुरस्त्रे निविस्पष्टबिम्बान्
त्राणापेक्षाधृतस्वप्रतिकृतिमनसा वीक्ष्य जातानुकम्पः छायाताक्ष्याणहीनाम् फणमणिमुकुरस्त्रेणि विस्पष्टबिम्बानि त्राणापेक्षाधृतस्वप्रतिकृतिमनसा वीक्ष्य जातानुकम्पः छायाताक्ष्याणहीनाम् फणमणिमुकुरस्त्रेणि विस्पष्टबिम्बानि त्राणापेक्षाधृतस्वप्रतिकृतिमनसा वीक्ष्य जातानुकम्पः तेषाम् दृष्ट्वाथ चेष्टाः प्रतिगरुडगणा शङ्कया तुङ्गरोषः सर्पम् दर्पोद्धतो नः शमयतु दुरितम् सर्पसन्तानहन्ता तेषाम् दृष्ट्वाथ चेष्टाः प्रतिगरुडगणा शङ्कया तुङ्गरोषः सर्पम् दर्पोद्धतो नः शमयतु दुरितम् सर्पसन्तानहन्ता तेषाम् दृष्ट्वाथ चेष्टाः प्रतिगरुडगणा शङ्कया तुङ्गरोषः सर्पम् दर्पोद्धतो नः शमयतु दुरितम् सर्पसन्तानहन्ता उच्छ्वासाकृष्टतारागणघटितमृषा मौक्तिका कल्पशिल्पः पक्षव्याधूतपाथो निधिकुहर गुहा गर्भदत्तावकाशः उच्छ्वासाकृष्टतारागणघटितमृषा मौक्तिका कल्पशिल्पः पक्षव्याधूतपाथो निधिकुहर गुहा गर्भदत्तावकाशः उच्छ्वासाकृष्टतारागणघटितमृषा मौक्तिका कल्पशिल्पः पक्षव्याधूतपाथो निधिकुहर गुहा गर्भदत्तावकाशः दृष्टिम् दंष्ट्राग्रदूतीम् पृथुषु फनभृताम् प्रेषयन्नुत्तमाङ्गेषु अङ्गैरङ्गानि रुन्धन्नवतु पिपतिषुः पत्रिणाम् अग्रणीर्नः दृष्टिम् दंष्ट्राग्रदूतीम् पृथुषु फनभृताम् प्रेषयन्नुत्तमाङ्गेषु अङ्गैरङ्गानि रुन्धन्नवतु पिपतिषुः पत्रिणाम् अग्रणीर्नः दृष्टिम् दंष्ट्राग्रदूतीम् पृथुषु फनभृताम् प्रेषयन्नुत्तमाङ्गेषु अङ्गैरङ्गानि रुन्धन्नवतु पिपतिषुः पत्रिणाम् अग्रणीर्नः आवेधः सौधशृङ्गातनुपरतगतेराभुजङ्गेन्द्रलोकात् श्रेणीबन्धम् वितन्वन् क्षणपरिणमितालातपातप्रकारः आवेधः सौधशृङ्गातनुपरतगतेराभुजङ्गेन्द्रलोकात् श्रेणीबन्धम् वितन्वन् क्षणपरिणमितालातपातप्रकारः आवेधः सौधशृङ्गातनुपरतगतेराभुजङ्गेन्द्रलोकात् श्रेणीबन्धम् वितन्वन् क्षणपरिणमितालातपातप्रकारः पायान्नः पुण्यपापप्रचयमय पुनर्गर्भकुम्भीनिपातात् पातालस्यान्तराले बृहति खगपतेर्निर्विघातो निपातः पायान्नः पुण्यपापप्रचयमय पुनर्गर्भकुम्भीनिपातात् पातालस्यान्तराले बृहति खगपतेर्निर्विघातो निपातः पायान्नः पुण्यपापप्रचयमय पुनर्गर्भकुम्भीनिपातात् पातालस्यान्तराले बृहति खगपतेर्निर्विघातो निपातः प्रत्यग्राकीर्न तत्तत्फणमणिनिकरे शङ्कुलाकोटिवक्त्रम् तुण्डाग्रम् संक्ष्णुवानः कुलगिरिकठिने कर्परे कूर्मभर्तुः प्रत्यग्राकीर्न तत्तत्फणमणिनिकरे शङ्कुलाकोटिवक्त्रम् तुण्डाग्रम् संक्ष्णुवानः कुलगिरिकठिने कर्परे कूर्मभर्तुः प्रत्यग्राकीर्न तत्तत्फणमणिनिकरे शङ्कुलाकोटिवक्त्रम् तुण्डाग्रम् संक्ष्णुवानः कुलगिरिकठिने कर्परे कूर्मभर्तुः पातालक्षेत्रपक्वद्विरसनपृतनाशालि विच्छेदशाली शैलीम् नः सप्तशैली लघिमदरभसः सौतु साध्वीम् सुपर्णः पातालक्षेत्रपक्वद्विरसनपृतनाशालि विच्छेदशाली
शैलीम् नः सप्तशैली लघिमदरभसः तु साध्वीम् सुपर्णः पातालक्षेत्रपक्वद्विरसनपृतनाशालि विच्छेदशाली शैलीम् नः सप्तशैली लघिमदरभसः तु साध्वीम् सुपर्णः पर्यस्यत्पन्नगीनाम् युगपदसमयान् अर्भकान् गर्भकोशात् ब्रह्मस्तम्भप्रकम्पव्यतिशजदखिलोदन्वदुन्निद्रघोषम् पर्यस्यत्पन्नगीनाम् युगपदसमयान् अर्भकान् गर्भकोशात् ब्रह्मस्तम्भप्रकम्पव्यतिशजदखिलोदन्वदुन्निद्रघोषम् पर्यस्यत्पन्नगीनाम् युगपदसमयान् अर्भकान् गर्भकोशात् ब्रह्मस्तम्भप्रकम्पव्यतिशजदखिलोदन्वदुन्निद्रघोषम् चक्षुश्चक्षुश्रुतीनाम् सपदिबधिरयत्पातु पत्रीश्वरस्य क्षिप्रक्षिप्तक्षमाभृक्षणघटितनभस्फोटमास्फोटितम् नः चक्षुश्चक्षुश्रुतीनाम् सपदिबधिरयत्पातु पत्रीश्वरस्य क्षिप्रक्षिप्तक्षमाभृक्षणघटितनभस्फोटमास्फोटितम् नः चक्षुश्चक्षुश्रुतीनाम् सपदिबधिरयत्पातु पत्रीश्वरस्य क्षिप्रक्षिप्तक्षमाभृक्षणघटितनभस्फोटमास्फोटितम् नः तोयस्कन्धो न सिन्धोः समघटतमितः पक्षविक्षेपभिन्नः पातालम् न प्रविष्टम् पृथुनि च विवरे रश्मिभिस्तिग्मरश्मेः तोयस्कन्धो न सिन्धोः समघटतमितः पक्षविक्षेपभिन्नः पातालम् न प्रविष्टम् पृथुनि च विवरे रश्मिभिस्तिग्मरश्मेः तोयस्कन्धो न सिन्धोः समघटतमितः पक्षविक्षेपभिन्नः पातालम् न प्रविष्टम् पृथुनि च विवरे रश्मिभिस्तिग्मरश्मेः तावद्ग्रस्ता हि वक्त्रक्षरितविषमशीपङ्ककस्तूरिकाङ्कः प्रत्यायातः स्वयूथ्यै स्थित इति विदितः पातु पत्रीश्वरो नः तावद्ग्रस्ता हि वक्त्रक्षरितविषमशीपङ्ककस्तूरिकाङ्कः प्रत्यायातः स्वयूथ्यै स्थित इति विदितः पातु पत्रीश्वरो नः तावद्ग्रस्ता हि वक्त्रक्षरितविषमशीपङ्ककस्तूरिकाङ्कः प्रत्यायातः स्वयूथ्यै स्थित इति विदितः पातु पत्रीश्वरो नः बद्धस्पर्धैरिव स्वैर्बहुभिरभिमुखैर्येककण्ठम् स्तुवाने तत्तद्विश्वोपकारप्रणयिसुरगणप्रार्थितप्राणरक्षे बद्धस्पर्धैरिव स्वैर्बहुभिरभिमुखैर्येककण्ठम् स्तुवाने तत्तद्विश्वोपकारप्रणयिसुरगणप्रार्थितप्राणरक्षे बद्धस्पर्धैरिव स्वैर्बहुभिरभिमुखैर्येककण्ठम् स्तुवाने तत्तद्विश्वोपकारप्रणयिसुरगणप्रार्थितप्राणरक्षे पायान्नः प्रत्यहन्ते कमपि विषधरम् प्रेषयामीति भीते सन्धित्सौ सर्पराजे सकरुणमरुणानन्तरम् धाम दिव्यम् पायान्नः प्रत्यहन्ते कमपि विषधरम् प्रेषयामीति भीते सन्धित्सौ सर्पराजे सकरुणमरुणानन्तरम् धाम दिव्यम् पायान्नः प्रत्यहन्ते कमपि विषधरम् प्रेषयामीति भीते सन्धित्सौ सर्पराजे सकरुणमरुणानन्तरम् धाम दिव्यम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः वादित्विपशिरोभङ्गपञ्चाननपराक्रमः श्रीमान् वेङ्कटनाथार्य स्थिरम् विजयताम् भुवि श्रीमते निगमान्त महादेशिकाय नमः।